श्रीदुर्गासप्तशती अष्टमोऽध्यायः। ध्यानम्। ॐ अरुणां करुणातरङ्गिताक्षीं। ॐ अरुणां करुणातरङ्गिताक्षीं। धृतपाशाङ्कुशबाणचापहस्तां। धृतपाशाङ्कुशबाणचापहस्तां। अणिमादिभिरावृतां मयूखैः। अणिमादिभिरावृतां मयूखैः। रहमित्येव विभावये भवानी। रहमित्येव विभावये भवानी। ॐ नमः चण्डिकायै। ॐ नमः चण्डिकायै। ॐ ऋषिरुवाच। ॐ ऋषिरुवाच। चण्डे च निहते दैत्ये। चण्डे च निहते दैत्ये। मुण्डे च विनिपातिते। मुण्डे च विनिपातिते। बहुलेषु च सैन्येषु। बहुलेषु च सैन्येषु। क्षयिते स्वसुरेश्वरः। क्षयिते स्वसुरेश्वरः। ततः कोपपराधीन। ततः कोपपराधीन। चेताः शुम्भः प्रतापवान्। चेताः शुम्भः प्रतापवान्। उद्योगं सर्वसैन्यानाम्। उद्योगं सर्वसैन्यानाम्। दैत्यानामादिदेशः। दैत्यानामादिदेशः। अद्य सर्वबलैर्दैत्याः। अद्य सर्वबलैर्दैत्याः। षडशीतिरुदायुधाः। षडशीतिरुदायुधाः। कम्बूनां चतुरशीतिर्। कम्बूनां चतुरशीतिर्। निर्यान्तु स्वबलैर्वृताः। निर्यान्तु स्वबलैर्वृताः। कोटिवीर्याणि 50। कोटिवीर्याणि 50। असुराणां कुलानि वै। असुराणां कुलानि वै। शतं कुलानि धौम्राणां। शतं कुलानि धौम्राणां। निर्गच्छन्तु ममाज्ञया। निर्गच्छन्तु ममाज्ञया। कालका दौर्हृदा मौर्याः। कालिका दौर्हृदा मौर्याः। कालकेयास्तथा सुराः। कालकेयास्तथा सुराः। युद्धाय सज्जा निरयान्तु। युद्धाय सज्जा निरयान्तु। आज्ञया त्वरिता मम। आज्ञया त्वरिता मम। इत्याज्ञाप्यासुरपतिः। इत्याज्ञाप्यासुरपतिः। शुम्भो भैरवशासनः। शुम्भो भैरवशासनः। निर्जगाम महासैन्य। निर्जगाम महासैन्य। सहस्रैर्बहुभिर्वृतः। सहस्रैर्बहुभिर्वृतः। आयान्तं चण्डिका दृष्ट्वा। आयान्तं चण्डिका दृष्ट्वा। तत्सैन्यमतिभीषणम्। तत्सैन्यमतिभीषणम्। ज्यास्वनैः पूरयामास। ज्यास्वनैः पूरयामास। धरणी गगनान्तरम्। धरणी गगनान्तरम्। ततः सिंहो महानाद। ततः सिंहो महानाद। मतीव कृतवान् नृप। मतीव कृतवान् नृप। घण्टास्वनेन तन्नाद। घण्टास्वनेन तन्नाद। मम्बिका चोपबृंहयत। मम्बिका चोपबृंहयत। धनुर्ज्या सिंहघण्टानां। धनुर्ज्या सिंहघण्टानां। नादापूरितदिङ्मुखा। नादापूरितदिङ्मुखा। निनादैर्भीषणैः काली। निनादैर्भीषणैः काली। जिज्ञे विस्तारितानना। जिज्ञे विस्तारितानना। तं निनादमुपसृत्य। तं निनादमुपसृत्य। दैत्यसैन्यैश्चतुर्दिशं। दैत्यसैन्यैश्चतुर्दिशं। देवी सिंहस्तथा काली। देवी सिंहस्तथा काली। सरोषैः परिवारिता। सरोषैः परिवारितः। एतस्मिन्नन्तरे भूप। एतस्मिन्नन्तरे भूप। विनाशाय सुरद्विषां। विनाशाय सुरद्विषां। भवायामरसिंहानां। भवायामरसिंहानां। अतिवीर्यबलान्विता। अतिवीर्यबलान्विता। ब्रह्मेश गुह विष्णूनां। ब्रह्मेश गुह विष्णूनां। तथेन्द्रस्य च शक्तयः। तथेन्द्रस्य च शक्तयः। शरीरेभ्यो विनिष्क्रम्य। शरीरेभ्यो विनिष्क्रम्य। तद्रूपैश्चण्डिकां ययुः। तद्रूपैश्चण्डिकां ययुः। यस्य देवस्य यद्रूपं। यस्य देवस्य यद्रूपं। यथा भूषणवाहनं। यथा भूषणवाहनं। तद्वदेव हि तच्छक्ति। तद्वदेव हि तच्छक्ति। रसुरान् योद्धुमाययौ। रसुरान्। समाययौ। हंसयुक्तविमानाग्रे हंसयुक्तविमानाग्रे साक्ष्यसूत्रकमण्डलुः साक्ष्यसूत्रकमण्डलुः आयाता ब्रह्मणः शक्तिर् आयाता ब्रह्मणः शक्तिर् ब्रह्माणि साभिधीयते ब्रह्माणि साभिधीयते। माहेश्वरी वृषारूढा माहेश्वरी वृषारूढा त्रिशूलवरधारिणी त्रिशूलवरधारिणी महाहिवलया प्राप्ता महाहिवलया प्राप्ता चन्द्ररेखा विभूषणा चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च कौमारी शक्तिहस्ता च मयूरवरवाहना मयूरवरवाहना योद्धुमभ्याययौ दैत्या योद्धुमभ्याययौ दैत्या नम्बिका गुहरूपिणी नम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिर् तथैव वैष्णवी शक्तिर् गरुडोपरि संस्थिता गरुडोपरि संस्थिता शङ्खचक्रगदासाङ्ग शङ्खचक्रगदासाङ्ग खड्गहस्ताभ्युपाययौ खड्गहस्ताभ्युपाययौ यज्ञवाराहमतुलं यज्ञवाराहमतुलं रूपं या बिभ्रतो हरे रूपं या बिभ्रतो हरे शक्तिः साप्याययौ तत्र शक्तिः साप्याययौ तत्र वाराही बिभ्रतीं तनुं वाराहीं बिभ्रतीं तनुं नारसिंही नृसिंहस्य नारसिंही नृसिंहस्य बिभ्रति सदृशं वपुः बिभ्रति सदृशं वपुः प्राप्ता तत्र सटाक्षेप प्राप्ता तत्र सटाक्षेप क्षिप्तनक्षत्रसंहतिः क्षिप्तनक्षत्रसंहतिः वज्रहस्ता तथैवैन्द्री वज्रहस्ता तथैवैन्द्री गजराजोपरि स्थिता गजराजोपरि स्थिता प्राप्ता सहस्रनयना प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा यथा शक्रस्तथैव सा ततः परिवृतस्ता परिवृतस्ता भिरीशानो देवशक्तिभिः भिरीशानो देवशक्तिभिः हन्यन्तामसुराः शीघ्रं हन्यन्तामसुराः शीघ्रं मम प्रीत्याह चण्डिका मम प्रीत्याह चण्डिका ततो देवी शरीरात्तु ततो देवी शरीरात्तु विनिष्क्रान्तातिभीषणा विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रा चण्डिका शक्तिरत्युग्रा शिवा शतनिनादिनी शिवा शतनिनादिनी सा चाह धूम्रजटिला सा चाह धूम्रजटिला मीशानमपराजिता मीशानमपराजिता। दूत त्वं गच्छ भगवन् दूत त्वं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयो पार्श्वं शुम्भनिशुम्भयो ब्रूहि शुम्भं निशुम्भं च ब्रूहि शुम्भं निशुम्भं च दानवावति गर्वितौ दानवावति गर्वितौ ये चान्ये दानवास्तत्र ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभतां त्रैलोक्यमिन्द्रो लभतां देवाः सन्तु हविर्भुजः देवाः सन्तु हविर्भुजः यूयं प्रयात पातालं यूयं प्रयात पातालं यदि जीवितुमिच्छथ यदि जीवितुमिच्छथ बलावले पादथ बलावले पादथ चेद्भवन्तो युद्धकाङ्क्षिणः चेद्भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तु तदा गच्छत तृप्यन्तु मच्छिवाः पिशितेन वः मच्छिवाः पिशितेन वः यतो नियुक्तो दौत्येन यतो नियुक्तो दौत्येन तया देव्या शिवः स्वयं तया देव्या शिवः स्वयं शिवदूतीति लोकेऽस्मिन् शिवदूतीति लोकेऽस्मिन् ततः सा ख्यातिमागता ततः सा ख्यातिमागता तेऽपि श्रुत्वा वचो देव्याः तेऽपि श्रुत्वा वचो देव्याः सर्वाख्यातं महासुराः सर्वाख्यातं महासुराः अमरसा पूरिता जगमुर् अमरसा पूरिता जगमुर् यत्र कात्यायनी स्थिता यत्र कात्यायनी स्थिता। ततः प्रथममेवाग्रे सरसक्त्र्यष्टिभिरष्टिभिः ववर्सुरुद्धतामर्षास्तां देवीममरारयः सा च तान् प्रहितान् बाणान् शूलशक्तिपरस्वधान् चिच्छेदलीलयाध्माता धनुर्मुक्तैर्महेषुभिः तस्याग्रतस्तथा काली शूलपातविदारितान् खट्वाङ्गपोथिताश्चारीन् कुरवती व्यचरत्तदा कमण्डलुजलाक्षेप हतवीर्यान् हतौजसः ब्रह्माणि चाकरो शत्रून् येन येन स्मधावति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्यान् जघान कौमारी तथा शक्त्यातिकोपना ऐन्द्रीकुलिशपातेन शतशो दैत्यदानवा पेतुर्विदारिताः पृथिव्यां रुधिरौघप्रवर्षिणः कुण्डप्रहारविध्वस्ता दष्ट्राग्रक्षतवक्षसः वाराहमूर्त्यान्यपतश्चक्रेण च विदारिता नखैर्विदारिताश्चान्यान् भक्षयन्ति महासुरान् नारसिंही चचाराजौ नादापूर्णदिगम्बरा चण्डाट्टहासैरसुराः शिवदूत्याभिदूषिता पेतुः पृथिव्यां पतितास्तांश्च खादाथ सा तदा इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वाभ्युपायैर्विविधैर् नेसुर्देवारिसैनिकाः पलायनपरान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमभ्याययौ क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुरः युयुधे स गदापाणि इन्द्रशक्त्या महासुरः ततश्चैन्द्री स्ववज्रेण रक्तबीजमताडयत् कुलिसेनाहतस्यासु बहुशुस्रावशोणितम् समुत्तस्थुस्ततो योधास्तद्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीराद् रक्तबिन्दवः तावन्तः पुरुषा जातास्। तद्वीर्यबलविक्रमा। ते चापि युयुधुस्तत्र। पुरुषा रक्तसंभवा। समं मातृभिरित्युग्र। शस्त्रपातातिभीषणम्। पुनश्च वज्रपातेन। शतमस्य शिरो यदा। ववाह रक्तं पुरुषास्। ततो जाता सहस्रशः। वैष्णवी समरे चैनं। चक्रेणाभिजगानः। गदया ताडयामास। ऐन्द्री तमसुरेश्वरम्। वैष्णवी चक्रभिन्नस्य। रुधिरस्रावसंभवैः। सहस्रशो जगद्व्याप्तम्। तत्प्रमाणैर्महासुरैः। शक्त्या जघान कौमारी। वाराही च तथासिना। माहेश्वरी त्रिशूलेन। रक्तबीजं महासुरम्। स चापि गदया दैत्यः। सर्वा एवाहनत्पृथक्। मातृः कोपसमाविष्टो। रक्तबीजो महासुरः। तस्या हतस्य बहुधा। शक्तिशूलादिभिर्भुवि। पपातयो वैरक्तौ। धस्तेना संक्षत्तसोऽसुरा। तैश्चासुरासृक्सम्भूतैः। रसुरैः सकलं जगत्। व्याप्तमासीत् ततो देवा। भयमा जग्मुरुत्तमम्। तान् विषण्डान् सुरान् दृष्ट्वा। चण्डिका प्राह सत्वरा। उवाच कालीं चामुण्डे। विस्तीर्णं वदनं कुरु। मच्छस्त्रपातसम्भूतान्। रक्तबिन्दून् महासुरान्। रक्तबिन्दोः प्रतीक्षत्वं। वक्त्रेणानेन वेगिना। भक्षयन्ति चररणे। तदुत्पन्नान् महासुरान्। एवमेष क्षयं दैत्यः। क्षीणरक्तो गमिष्यति। भक्ष्यमाणास्त्वया चोग्रा। न चोत्पत्स्यन्ति चापरे। इत्युक्त्वा तां ततो देवी। शूलेनाभिजिघानतम्। मुखेन काली जगृहे। रक्तबीजस्य शोणितम्। ततो सा वा जघानाथ। गदया तत्र चण्डिकां। न चास्या वेदनां चक्रे। गदापातोऽल्पिकामपि। तस्या हतस्य देहात्तु। बहुशुस्रावशोणितम्। यतस्ततस्तदवक्त्रेण। चामुण्डा सम्प्रतीक्षति। मुखे समुद्गता येस्या। रक्तपातान् महासुरा। तांश्च खादाथ चामुण्डा। तांश्च खादाथ चामुण्डा। पपौ तस्य च शोणितम्। पपौ तस्य शोणितम्। देवी शूलेन वज्रेण। देवी शूलेन वज्रेण। बाणैरसिभिरिष्टिभिः। बाणैरसिभिरिष्टिभिः। जघान रक्तबीजं तं। जघान रक्तबीजं तं। चामुण्डा पीतशोणितम्। चामुण्डा पीतशोणितम्। सपपात महीपृष्ठे। सपपात महीपृष्ठे। शस्त्रसङ्घसमाहतः। शस्त्रसङ्घसमाहतः। नीरक्तश्च महीपाल। नीरक्तश्च महीपाल। रक्तबीजो महासुरः। रक्तबीजो महासुरः। ततस्ते हर्षमतुल। ततस्ते हर्षमतुल। मवापुस्त्रिदशा नृप। मवापुस्त्रिदशा नृप। तेषां मातृगणो जातो। तेषां मातृगणो जातो। ननर्ता शृङ्गमदोद्धतः। ननर्ता शृङ्गमदोद्धतः। ॐ श्री मार्कण्डेय पुराणे सावर्णिके मनवन्तरे देवी माहात्म्ये रक्तबीजवधो नामाष्टमोऽध्यायः। श्री जगदम्बार्पणमस्तु। इसी प्रकार सरलता से दुर्गा सप्तशती सीखने के लिए वीडियो को सब्सक्राइब करें एवं आगामी वीडियो की सूचना पाने के लिए बेल आइकन के बटन को दबाएं। जय जय श्री जगदम्बार्पणमस्तु।